શ્રી ગણપતિ અથર્વશીર્ષ પારાયણ કરીશું. શ્રી ગણેશાય નમઃ. ઓમ નમસ્તે ગણપતયે. ત્વમેવ પ્રત્યક્ષમ તત્ત્વમસી. ત્વમેવ કૈવલમ કર્તાસી. ત્વમેવ કૈવલમ ધર્તાસી. त्वमेव केवलं हर्तासि. त्वमेव सर्वं खलिदं ब्रह्मासि. त्वं साक्षादात्मासि नित्यं. ऋतं वच्मि सत्यं वच्मि. अवत्वं माम् अवभक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अमानुजानमवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोर्ध्वातात् अवाद्धरातात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः. त्वं मानन्दमयस्त्वं ब्रह्ममयः. त्वं सच्चिदानन्दात्ययोषि. त्वं प्रत्यक्षं ब्रह्मासि. त्वं ज्ञानमयो विज्ञानमयोषि. सर्वं जगदिदं त्वत्तो जायते. सर्वं जगदिदं त्वस्ततिष्ठति. सर्वं जगदिदं त्वयि लयमिषति. सर्वं जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नलो निलो नभः. त्वं चत्वारि वाक्पदानि. त्वं गुणत्रयातीतः. त्वं वस्थात्रयातीतः. त्वं देहत्रयातीतः. त्वं कालत्रयातीतः. त्वं मूलाधारस्थितोऽसि नित्यम्. त्वं शक्तित्रयात्मकः. त्वं योगिनोऽध्यायन्ति नित्यम्. त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वम् अग्निस्त्वम् इन्द्रस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमा स्वं ब्रह्म भुवश्वोरम्. गणादीन् पूर्वमुच्चार्य वर्णादिस्तदन्तरम्. अनुस्वारः परतरः. अर्धेन्दुलसितम् तारेण रुद्धम्. एतत्त्वमनुस्वरूपम्. गकारः पूर्वरूपम्. अकारो मध्यमरूपम्. अनुस्वारस्यान्त्यरूपम्. बिन्दुरुत्तररूपम्. नादः सन्धानम्. संहिता सन्धिः. शैषा गणेशविद्या. गणकऋषिः. निच्रुतगायत्री छन्दः. गणपतिर्देवता. ॐ गणपते नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम्. रदं च वरदं हस्ते बिभ्राणामुशकध्वजम्. रक्तं लम्बोदरं शूर्प कर्णकं रक्तवाससं. रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैषु पूजितम्. हस्तानुकम्पिनं देवं जगत्कारणमच्युतम्. आविर्भूतं च सृष्टादे प्रकृतेः पुरुषात्परम्. एवं ध्यायति यो नित्यं स योगी योगिनां परः. नमो व्रातपतये नमो गणपतये नमः प्रथमपतये. नमस्ते सुरम्बोदराय एकदन्ताय विघ्ननाशिने शिवसूताय श्रीवरदमूर्तये नमः. श्रीगणेशाय नमः. ॐ शान्तिः शान्तिः शान्तिः.